भविष्यपुराणम् उत्तरपर्व एकोनसप्तत्यधिकशततमोऽध्यायः। अन्नदान माहात्म्यवर्णनम्। श्रीकृष्ण उवाच। अन्नदानस्य माहात्म्यं कथयामि तव नघ, यत्प्रोक्तं ऋषिभिः पूर्वं तदीयैकमना शृणु। ददस्वान्नं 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 युधिष्ठिर, सद्यस्तुष्टिकरं लोके किं दत्तेन परेण ते। रामेण दशरथेना वनस्थेन निजानुजः, निर्वेदात् यत्पुरा प्रोक्तस्तदहं प्रब्रवीमि ते। पृथिव्यामन्नपूर्णायां वयमन्नस्य काङ्क्षिणः, सौमित्रे नूनमस्माभिर्न ब्राह्मणमुखे हुतम्। यदुच्यते कर्मबीजं तस्यावश्यं फलं नरैः, प्राप्यते लक्ष्मणास्माभिर्नान्नं विप्रमुखे हुतम्। यत्र प्राप्यं तदप्राप्यं विद्यया पौरुषेण वा, सत्यो लोकप्रवादोऽयं न दत्तमुपतिष्ठति। भक्षोपयोगादन्नस्य दानं श्रेयस्करं परम्। प्रकारान्तरभोज्यानि दानान्यन्यानि भारत, अन्नमेव परं दानं सत्यवाक्यं परं पदम्। बुद्धिश्चार्थात् परो लोभः सन्तोषपरमं सुखम्। स्नातानामनुलिप्तानां भूषितानां च भूषणैः, न सुखं न च सन्तोषो भवेदन्नादृते नृणाम्। श्वेतो नाम महीपालः सार्वभौमो भवत्पुरा, तेनेष्टं बहोभिर्यज्ञैः सङ्ग्रामा बहवोजिताः। दानानि च प्रदत्तानि धर्मतः पालिता मही, भुक्ता भोगा सुविपुला शत्रूणां मूर्धनि स्थितं। वानप्रस्थेन विधिना त्यक्त्वा राजश्रियं नृप, स्वर्गं जगाम भुक्त्वा तु पूज्यमानो मरुद्गणैः। विमानमर्कप्रतिमं प्रतिपेदे मुदायुतः, तत्रास्ते रममाणोऽसौ साकं विद्याधरैः सुखम्। प्रसिद्धैः स्तूयते सिद्धैः सेव्यतेऽप्सरसां गणैः, गन्धर्वैर्गीयते हृष्टैः शक्रेणाप्यनुगम्यते। दिव्यमाल्याम्बरधरो दिव्याभरणभूषितः, स च नित्यं वितानाग्र्यात् अवतीर्य महीतलम्। स्वमांसान् यत्ति कौन्तेय पूर्वं त्यक्त्वा कलेवरम्। तच्चरीरं तथैवास्ते रक्षितं पूर्वकर्मभिः, स कदाचित् सुरेशानं ब्रह्माणं समुपस्थितः। प्रणम्य प्राञ्जलिर्भूत्वा निर्वेदादिदमब्रवीत्, भगवन्स्त्वत्प्रसादेन प्राप्तं स्वर्गसुखं मया। सर्वेषामपि सम्पूज्यः सुराणां सुरपुङ्गव, किं तु क्षुद्बाधतेत्यर्थं स्वर्गस्तस्यापि मे प्रभो। यया मांसान्यहं स्वस्य भक्ष्याम्यशनं विना। ब्रह्मोवाच। श्वेतबीजनसम्पन्न श्वेतशृणु वचो मम,
त्वयाधीतं हुतं दत्तं गुरवः परितोषिताः नाशनं भवता दत्तं यद्विजेभ्यो नराधिप अनन्नदानस्य फलं त्वयेदम् उपभुज्यते तर्ह्यन्नदानतो नान्यच्छरीरारोग्यकारकम् नान्यद् अन्नादृते पुंसां किञ्चित् सञ्जीवनौषधम् महीं गत्वा महाराज कुरुष्व वचनं मम तपस्वाध्याय सम्पन्ने शास्त्रज्ञे सञ्जीतेन्द्रिये येन सम्पद्यते तृप्तेरक्षयाक्ष्मापन्तते तव येन सम्पद्यते तृप्तेरक्षयाक्ष्मापते तव विरिञ्चेर्वचनाद्गत्वा त्वरा युक्तो महीतलम् अगस्त्यं भोजयामास भक्त्या भरतसत्तमा भोजयित्वा ततः प्रादात् दक्षिणां क्षीणकल्मषः एकवलिं स्वकात्कण्ठात् समुत्तार्य समुज्ज्वलां ततो दुन्दुभिघोषेण पूजितसुरसत्तमैः श्वेतस्तृप्तो गतस्वर्गं दत्त्वान्नं दक्षिणायुतम् पौलस्त्ये निहते पश्चात् देवदानव संकटे रामायैकवलिं प्रादात् अगस्त्ये परया मुदा एतदन्नस्य माहात्म्यं कथयाम्यः परं च ते न चान्नादः परं किञ्चित् सत्यं तव मयोदितम् अन्नं वै प्राणिनां प्राणाम् अन्नमोजो बलं सुखम् एतस्मात् कारणात् सद्भिरन्नदः प्राणदः स्मृतः सुदूरादाशया यस्य गृहं प्राप्ता बुभुक्षिताः तृप्ता प्रतिनिवर्तन्ते कोऽन्यस्तत्सदृशः पुमान् दीक्षित कपिलासत्री राजा भिक्षुर्महोदधिः दृष्टमात्रा पुनन्त्येते तस्मात् पश्यन्ति नित्यशः एकस्याप्यतिथेरन्नं यप्रदादुत्मशक्तिमान् एकस्याप्यतिथेरन्नं यप्रदात् उमाशक्तिमान् तस्यारम्भै परिक्लेशैर्वसत् किं फलं गृहे शक्यते दुष्करेऽप्यर्थे चिररात्राय जीवितुं न त्वाहारविहीनेन शक्यं वर्तयितुं चिरम् भुक्त्वा गृहे गृहस्थस्य मैथुनं यश्च सेवते यस्यान्नं तस्य ते पुत्रा इति प्राहुर्मनीषिणः दुष्कृतं हि मनुष्याणाम् अन्नमाश्रित्य तिष्ठति यो यस्यान्नं समश्नाति सत्तस्याश्नाति दुष्कृतम् वनस्पति गते सोमे परान्नं यस्तो भुञ्जति तस्य मासकृतं पुण्यं दातारम् उपगच्छति कस्मान्न दीयते नित्यं कस्मादन्नं न दीयते यस्येदृशी फलवाप्तिः कथिता पूर्वसूरिभिः भिक्षां वा पुष्कलां वापि हन्तकारं द्विजातये भोजनं वा यथालाभम् अदत्त्वा किल्बिषम् येनायुतं सहस्रं वा भुजितं स्याद्विजन्मनाम् तेन ब्रह्मगृहासन्नं नूनं बद्धं कुटीरकम् वाराणस्यां पुरा पार्थ वणिगापणजीवनः धनेश्वर इति ख्यातो देवब्राह्मणपूजकः
तस्यापनैकदेशे तु मुक्त्वाण्डं पाण्डोरच्चवीं स सर्पस्तद्देशात् वणिग्दृष्ट्वा वेशङ्कितः तदण्डं वणिजातेन दृष्टं कारुण्यबुद्धिना ततः प्रभृत्यनुदिनं ररक्ष च पुपोष च निर्जगाम दिनैकैश्चेद्भित्वाण्डं सर्पपोतकः तं वनिक्षीरपानाद्यैरुपचारैरवर्धयत् लिलीहे घृतभाण्डानि जिघ्रे च गन्धसञ्चयान् ललोठ पां सुप्रकरे चचारवारे मध्यगः वणिज रक्ष्यमाणस्य स्नेहाच्चाहरः पुनः जगाम सुमहान् कालो भवदेशभयङ्करः अतैकस्मिन् दिने गङ्गां गतस्नातुं त्रैलोकगां वणिगापणे पन्यविदं स्थापयित्वा सुतं मतं व्यवहर्तुं समारब्धं वणिक्पुत्रेण धीमता ददाति प्रतिगृह्णाति घृततैलवैक्षवम् व्यवहाराकुलतया पादयोरन्तरेण सह सर्पश्च चापल्यात् वणिक्विक्षेपमभ्यगात् जानन्नपि तद्वृत्तान्तं निदाने नियतिर्वशात् त्रासात् सन्तर्जयामास बलेन पदचारिणम् समयित समुत्थाय मूर्धानमवरुह्य च उवाच दारुणतरं वचनं पन्नगाधमः शरणागतं पोषितं च तव पित्रा प्रियङ्करम् कस्मान्मां हंसि दुष्टात्मन् कथं जीवन् विमोक्ष्यसे अनन्तरं कलकलसञ्जातो रोदतां नृणां धनेश्वरसुतो दष्टः सर्पेणाप्ये भृशाकुलः अच्युतानन्त गोविन्द कृष्ण कृष्णेत्युदीरयन् धनेश्वरोऽप्यनुप्राप्तः प्रोवाचाकुलया गिरा किं कृतं मम पुत्रेण तव प्रव्रगविप्रियम् यदयं भवता मूर्ध्नि स्वभोगेनाविवेष्टितः मूर्खमित्रं सुसम्बन्धं हि न जाति जनो हि यः यः करोत्यबुधोऽङ्गारान् स स्वहस्तेन कर्षति तमोवाच च सर्पोऽसौ बाष्पगदया गिरा निरपराधो भवतः पुत्रेणाहं समाहतः तदाहं पश्यतस्तेद्य दशाम्येनं नराधिप यथा न भूयो भूतानां भवेदस्मात् क्वचिद् भयम् धनेश्वर उवाच उपकारं व्रतं भक्त्या स्नेहपारो न यस्य च सतमार्गम् अपक्रम्य प्रयातक्येन वार्यते क्षणमात्रं प्रतीक्षस्व यावदेव शिशुर्मम और्ध्वदेहिककर्माणि करोति स्वयमात्मनः एवमुक्ता गृहं गत्वा यतीनां ब्रह्मचारिणां सहस्रं भोजयामास घृतपायसभोजनैः समुत्थाय ततः सर्वे ब्राह्मणाः हृष्टमानसाः वणिक्पुत्रस्योत्तमाङ्गे चिक्षुपो कुसुमाक्षतान् वणिक्
पुत्र चिरञ्जीव नश्यन्तु तव शत्रवः अभीष्टफलसंसिद्धिरस्तु ते ब्राह्मणाज्ञया ततः स दुष्टप्रकृतेर्विप्रवाग्वज्रताडितः पन्नगो नगसङ्काशः पपात च ममार च विपन्नं पन्नगं दृष्ट्वा त्रस्तचक्षुर्धनेश्वरः आकिमेतद् इति प्रोच्य विषादं मगमत्परम् पोषितोऽयं मया बालः पालितो लालितस्ततः ममापचारात् पञ्चत्वम् आपन्नपवनाशनः उपकारिषु यः साधुः साधुत्वे तस्य को गुणः अपकारिषु यः साधुः स साधु सद्भिरिष्यति इत्येवम् अवधार्यासौ दुःखसन्तप्तमानसः बुभुजेनाकुलतया न च सुष्वापतां निशाम् ततः प्रभाते गङ्गायां स्नात्वा सन्तर्प्य देवताः सहस्रं भोजयामास पुनरेव द्विजन्मनां तैर्भुक्तैरिष्टसंसिद्धैर्ब्राह्मणैरणो मोदितः वणिक्प्राह ममाभीष्टं सञ्जीवत्वेषपन्नगः ततो द्विजवरोन्मुक्तैरम्भुभिः परेषिञ्चितः उदत्तिष्ठत् अहीनाङ्गः सहसा हि महाकुलः प्रहर्षमतुलं लेभे दृष्ट्वा तं पुरतस्थितं प्रत्यग्रावयवं दृष्ट्वा सृक्किणी परिलेलिहम् साधुवादो महाञ्जातः प्रशसं स्वर्धनेश्वरं पुरीनिवासिनः सर्वे विस्मयोत्फुल्ललोचनाः सहस्रभोज्यमाहात्म्यं कथितं ते युधिष्ठिर सम्यक् श्रद्धा प्रयुक्तस्य किमन्यत् कथयामि ते यच्छन्त्येनुदिवसं द्विजपुङ्गवानाम् अन्नं विशुद्धमनसो भृशमागतानां मर्त्ये विहृत्य सुचिरं ससुहृज्जनास्ते प्रेत्य प्रयान्ति भवनं मुदिता मुरारेः प्रेत्य प्रयान्ति भवनं मुदिता मुरारेः इति श्रीभविष्ये महापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे अन्नदानमाहात्म्ये वर्णनं नामैकोनसप्तत्युत्तरशततमोऽध्यायः।